येनाक्षरसमायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं प्ररुचिं भाष्यकारं प्रतिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयमस्कृत्य तदुक्तेष्वलिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रान्तीचनैर्गुणैर्महर्षोष्टूयमानोऽप्यगुणो विभुर्विजयते ताम्। ह्यः प्रत्यय विधायकं सूत्रं वयं पठितवन्तः। तत्र सूत्रस्य अर्थः दलसार्थक्यम् एवम् उदाहरणम् एतावत् ह्यः उपपादितमस्ति। तत्र अध्यक्षाणाम् आदेशो वर्तते तत्त्वबोधिसहितमिति यावच्छक्ति मया उक्ताः विषयापि बालमनोरमा व्याख्यानं व्याख्यां च पठन् केवलं विशेषः मध्ये अस्ति चेत् व्याख्यास्यामि। गुप्तिभ्यः इत्यतः वर्तते इच्छायाः श्रुतत्वात् तां प्रत्येव कर्मत्वं विवक्षितम्। कृपया पुस्तकम् अस्ति चेत् भवन्तः सर्वेपि पुस्तकम् एकवारं पश्यन्तु। मनोरमा व्याख्या अहं पठामि। अत्र इच्छायाः श्रुतत्वात् तत्र कर्मणः इति उक्तं तां प्रति अथवा किं क्रिया निरूपिता कर्म स्वीकर्तव्यम् इति शङ्कायाम् उक्तम्। इच्छायाः श्रुतत्वात् सन्निहितत्वात् तां प्रत्येव कर्मत्वं चितं तथा समानकर्तृत्वमपि समानकर्ताभ्यः नेट्वर्क् समस्या मध्ये मध्ये एवं कदाचित् भवेत् क्षन्तव्यः। कर्मेति स्ववाचकशब्दात् कर्म इति या क्रिया अत्र कर्मत्वेन विवक्षिता। यथा पठितुम् इच्छति इत्युक्ते पठधातुः अत्र स्वीक्रियते। इच्छति क्रियायां पठधातुः कर्म, पठनक्रिया कर्म, अतः तद्वाचकः पठधातुः स्वीक्रियते। स्ववाचकशब्दद्वारा धातुः समानाधिकरणेन अन्वयति। कर्म यः धातुः, कर्मभूतः यः धातुः इति। एवञ्च इच्छासमानकर्तृकत्वे सति इच्छा कर्मीभूतः यः व्यापारः तद्वाचकात् धातुः इच्छायां सन्वास्यादिति फलति। तदाह इशिकर्मणः इत्यादि। इशिः इच्छा, इशिना एककर्तृकत्वात् इशिकर्मीभूतव्यापारवाचकात् धातोः इत्यर्थः। ननु समानकर्तृकादित्युक्तीव धातोरिति लब्धम्। यः एते विचाराः कृताः एकवारं स्मारयामि। समानकर्तृकादित्युक्तीव समानः कर्ता यस्य सः समानकर्तृका धातुः इत्युक्तीव धातोरिति लब्धम्। धात्वर्थव्यापाराश्रयस्यैव कर्तृत्वात् इत्यतः समानः कर्ता, कर्ता नाम व्यापाराश्रयः, व्यापारवाचकस्य धातुः। तस्मात् धातोः इति लभ्यते एव। पुनः धातुग्रहणं किमर्थम् इति चेत् धातोरिति विहितस्यैव प्रत्ययस्य आर्धातुकत्वम्, आर्धातुकं शेषः इत्यत्र तथा व्याख्यातम्। तस्मात्
अत्र सनः आर्धातुकसंज्ञार्थं धातोः परस्य परः न तु धातोः परः सन् धातोः परस्य सनः आर्धातुकसंज्ञा इति नोक्तम् धातोर्विहितस्य सनः एव आर्धातुकसंज्ञा इत्युक्तम् तत्र गुप्तिस्किभ्यः सन् इत्यत्र धातोः इति ग्रहणं न कृतम् अतः तस्य सनः आर्धधातुकसंज्ञा नास्ति अतः तत्र इडागमादिकं नास्ति न तु धातोः परः इति अन्यथा जुगुप्सते इत्यत्र धातोरिति अविहितस्यापि गुप्तिस्किभ्य आर्धधातुकत्वापत्तेरिति भावः तत्र गुपधातोर्विहितः यः सन् तत्र धातोः इति पदम् उच्चार्य विहितः नास्ति यदि धातोः परस्य इत्युक्ते आर्धधातुकं शेषः इत्युक्ते इंशिद्भ्यः अन्यः धातोः परः प्रत्ययः आर्धधातुकसंज्ञः स्यात् इति उच्येत तर्हि गुप्तिस्किभ्यः सन् उपधातोः सन्प्रत्ययः विधीयते तत्र गुप्पयेः परः सत्प्रत्ययोऽस्ति इत्यतः तस्य आर्धधातुकसंज्ञा स्यात् आर्धधातुकसंज्ञायां सत्यां पुगन्तलघूपधस्य च इत्येवं तत्र सार्वधातुकार्धधातुकयोः परयोः खलु लघुपदगुणः विहितः सः लघुपदगुणः जुगुप्सते इत्यत्र अथवा अनिष्टरूपापत्तिः अस्य सनः अर्धधातुकत्वे प्रमाः इदानीं पठुधातोः यः सन् इत्युक्ते धातोः कर्मणसमानकर्तृकादिच्छायां वा इति सूत्रेण यः सन् विहितः तस्य आर्धधातुकत्वे फलं किमिति चेत् इडागमः ततः द्वित्वं तत्र सामान्यकार्याणि सर्वदा स्मर्तव्यानि सन्नन्ते सर्वत्र द्वित्वम् अभ्याससंज्ञा स्वन्यतः अकारः अस्ति चेत् एतत् सर्वं सामान्यकार्यं भवति पठितुमिच्छति भावः तुमुनस्थः अव्ययीकृतो भावे इत्युक्तेः धात्वर्थः एव भावः इत्युच्यते तथा च पठितुम् इत्यस्य पठनक्रिया इत्येव अर्थः तस्मिन् पठने इच्छाकर्मत्वम् इच्छासमानकर्तृकत्वं च सनागम्यते सन् प्रत्ययः तस्मिन् अर्थे भवति इत्यतः अत्र पठ स इत्यत्र इच्छाकर्मत्वम् इच्छासमानकर्तृकत्वं च पठ धातुः वर्तते इत्यतः तत्र तथा च स्वकर्तृकं पठनम् इच्छति इत्यर्थे पिपठिषति इति शब्दो वर्तते इत्युक्तं भवति अस्तु एतावता तत्र विचारः समापितः एवं तत्त्वबोधिन्यामपि तथा विशेषः तत्र नास्ति अतः अग्रे गच्छामः समानकर्तृकादिति किं शिष्याः इच्छति गुरुः इदानीमस्ति एतदेकवारं चिन्तयामः पठितुम् इच्छति इत्यत्र लट्लकारे पिपठिष इति जाते पठधातोः सन् प्रत्ययः ततः पठस सनः आर्धधातुकसंज्ञा इडागमः ततः संज्ञकोः इति द्वित्वं द्वित्वे सति अभ्यासकाले पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः कृतेषु पठ इष इति जाते संज्ञकः इति सूत्रेण अभ्यासस्य अकारस्य इकारादेशो भवति पिपठ इष इति भवति ततः पिपठिष्यति इदानीं
क्षम्यतां विघ्नेन बाधितः पुनरपि वदिष्यामि। पिपठिषति इत्यत्र लटिरूपाणि प्रदर्शितानि। इदानीं सर्वेषु लकारेषु एकैकं रूपं प्रदर्शयामि, तद्दृष्ट्वा गच्छामः। तत्र पिपठिष इति धातुः सनाद्यन्ता धातुः इति धातुसंज्ञायाम् इदानीं परोक्षे लिट्लकारो विधीयते। तत्र इदानीम् अयं स्वाभाविको औपदेशिकः धातुः न। दशगण्याम् उपदिष्टाः उपद्विषसहस्रं धातवः, अयम् औपदेशिकः धातुर्न, प्रत्ययान्तः धातुः। सन् प्रत्यये कृते सन् प्रत्ययान्तः सनाद्यन्ता धातुः इति धातुसंज्ञा कृता। इदानीं यदा लिट्लकारः क्रियते, लिट्लकारे सति अनुबन्धलोपे लस्य इदानीं टिपादेः वक्तव्यः, किन्तु कास् प्रत्ययात् आममन्त्रे इदमपि सूत्रं प्रायः ज्ञातमस्ति तिङन्तप्रकरणे। कास् प्रत्ययात् आममन्त्रे लिटि, प्रत्ययान्तात् धातोः आम् प्रत्ययः स्यात् लिटि इति उक्तं। तस्मात् तत्र आम् भवति। पिपठिष आम्। इदानीम् आमः आर्धातुकसंज्ञा वर्तते, अतो लोपः इत्येवं लोपः पिपठिषाम् इत्यस्ति। आमः इति लिट्लकारस्य लुग् भवति, लेः लुग् भवति। लुगि सति यथा अस्माभिः पूर्वं ज्ञातमस्ति, क्रीचानुप्रयुज्येते अनुप्रयुज्यते लिटि इति उक्तम्। आमन्तात् क्रभ्वस्तयः लिट्पराः अनुप्रयुज्यन्ते इति तिङन्तप्रकरणे ज्ञातमस्ति। आम् प्रत्ययः कृतः आमन्तात् कृ लिट् कृ भू अस् एते त्रयः। तत्र इदमपि ज्ञातमस्ति भवद्भिः, कृ भू अस् इत्येतेषां व्यापारसामान्यबोधकत्वं भवति। आमः प्रकृतिभूतः यः सः क्रिया सामान्यं बोधयति, सामान्यविषयेषु एव भेदः इत्येवं पूर्वं व्याख्यातमस्ति। तद्रीत्या तत्र कृ लिट् इति क्रिया तिङन्तक्रिया अस्ति। अत्र पिपठिष आम् इत्यस्ति, उभयपदित्वं प्राप्तं। तदा आम् प्रत्ययवत् क्रयोर्प्रयोगस्य इत्युक्तं, तदा आत्मनेपदित्वम्। अत्र सः प्रसङ्गो नास्ति। पिपठिष इति पठधातुः अथवा पिपठिष इति धातुः यः अस्ति सः परस्मैपदयोग्यो वर्तते। तस्मात् अत्र आत्मनेपदस्य प्रसङ्गो नास्ति। यथा अनुप्रयुज्यमानात् क्रियः आम् प्रत्ययवत् परं भवति इति उक्तम्, आत्मनेपदं भवति इति उक्तम्। तत्रैव पूर्ववदित्यनुवर्त्य, पूर्ववत्सनः इति पूर्ववदित्यनुवर्त्य पूर्ववदेव आत्मनेपदं भवति इति नियमः कृतः। तस्मात् आम् प्रकृतिभूतः धातुः आत्मनेपदयोग्यः चेत् तदा एव कर्तृगामिनि क्रियाफले आत्मनेपदं भवति, परगामिनि परस्मैपदम् इति व्यवस्था अस्ति। किन्तु इदानीमत्र कर्तृगामिनि क्रियाफले आत्मनेपदं न भवति। कुतः? अतः आमः धातुः पिपठिष इति धातुः किमस्ति, परस्मैपदी वर्तते। तस्मात् तत्र परस्मैपदमेव प्रयोक्तव्यम्। पिपठां चकार, क्रिधातोः लिटि चकार इति रूपं भवति, पिपठिषां चकार। अनन्तरं लुट्लकारे पिपठिषिता, अयं धातुः अनेकात् धातुः भवति इत्यतः पठधातुः द्वित्वादिकं यदा क्रियते शनि सति सनाद्यन्ता धातुः इति धातुः नूतनो धातुः, पठधातुरपि सेट्। अयमपि अनेकात्, सन्देहः एव नास्ति। तस्मात् इडागमः जायते। पिपठिषिता इति रूपं, यथा भविता इत्यादौ पठिता इति रूपं साध्यते। पिपठिष पिपठिष इत्यत्र अत्रापि लुट्लकारः यदा भवति तत्र तास् विकरणप्रत्ययः पिपठिष तास् इत्यस्ति। अतो लोपः इत्येवम् अकारस्य लोपः, तासः आर्धधातुकसंज्ञा वर्तते, अतो लोपः इत्येवम् अतो लोपः। तदा तासः इडागमः भवति। तत्र डा आदेशः अस्ति प्रत्ययस्य स्थाने।
अपस्यापटेर्लोपः रिक्तसामर्थ्यात् इत्यादि उक्तं यथा प्रक्रिया पूर्वमुक्ता। पिपठिष इता पिपठिषिता आसित्यस्य लोपे इति रूपं भवति। एवम् आर्धधातुके सर्वत्र अथो लोपः इति भवति। लृट्लकारे पिपठिष्यति इति रूपं, तत्र विशेषो नास्ति, ज्ञायते। अनन्तरं पिपठिषतु, अपिपठिषत्, पिपठिषेत्, पिपठिषेत् इति विधिलिङ्गकारे पिपठिष इति जाते, ततः विधिलिङ्गकारे इति प्रत्यये इकारस्य लोपे सार्वधातुकसंज्ञायां षड्विकरणप्रत्यये अतो गुणे इति परलोपे पिपठिष तु इत्यवस्थायां व्यासप्रश्नेषु उदात्तु निच्च इति यासुडागमे सुडागमे च पिपठिष यास स्तुत् इति स्थिते लिङ्गस्थलोपोऽनन्त्यस्य इत्येवं उभयोः सकारयोः निवृत्तौ पिपठिष यात् इति जाते। इदानीम् अतः परत्वेन अतो येयः इत्येवं यादेशो भवति या इत्यस्य। पिपठिष इयत् गुणे पिपठिषेयत् यकारस्य लोपो व्योर्मुलि इत्येवं लोपे पिपठिषेत् इति रूपं भवति। पिपठिषेत्, पिपठिषेतां, पिपठिषेयुः इत्यादि। आशीर्लिङ्गकारे पिपठि पिपठिष यास् स्ते यथा भूयादित्यत्र संयोगान्ते च तत्र कर्तव्यं। पिपठिष इत्यत्र अतो लोपः इत्येवम् अकारस्य लोपः कर्तव्यः। पिपठिष्यात् इति रूपम्। इति लुङि प्रत्यय इतश्च इति श्रीलुङि श्रेः सिच् इति सिज् विकरणप्रत्ययः इडागमः भवति। अपिपठिष अपिपठि इस् सिचः इडागमः। ततः तु इत्यस्य ईडागमः अस्ति सिचो इत्येवम् ईडागमः भवति। तदा किं जातम्? पिपठिष इस् ईत् इत्यवस्थायाम् अतो लोपः इति लोपः कर्तव्यः। इत ईति इति सलोपे सति सर्वदीर्घे सति अपिपठिषीत् इति रूपं सिद्धम्। अपिपठिष्यत् अपिपठिष्यत् अपिपठिशिष्यत् इति रूपं भवति लृङ्लकारे। एवञ्च दशसु लकारेषु एकैकं रूपम् उदाहरणार्थं मया उक्तम्। यत्र विशेषः अस्ति तत्रैव उपपाद्यते। सर्वे धातवः अत्र रूपसाधनाय न स्वीक्रियन्ते। यत्र विशिष्टं किञ्चित् बोधयितुम् अस्ति, बोधनीयमस्ति, स एव धातुः पिपठिषति इति जातम्। एतत् सदृशाः अकारूपन्ताः धातवः एवमेव रूपं प्राप्नुवन्ति। जिगमिषति, जिजनिषति अस्माभिः ज्ञातव्यम्। इदानीम् अदभक्षणे इति धातुरस्ति। तत्र अद् इति धातुः, तस्मात् सन्प्रत्ययोक्तः कः अर्थः? अत्तुम् इच्छति। अद् धातोः तुम् प्रत्यये अत्तुम् इति भवति। उक्तं तुम् भावे भवति इति अदनम् इत्यर्थः। अत्तुम् इत्यस्य अदनम् इत्यर्थः। अदनम् इच्छति, इच्छति क्रियायां कर्म अस्ति। तस्मात् कर्मभूतात्, इच्छति क्रियायां कर्मभूतात् तत्समानकर्तृकात् अद् धातोः इदानीं सन् प्रत्ययः भवति। अद् सन्, अद् स इत्यस्ति। अयं धातुः अनिट् धातुः। अद् धातोः इडागमः नास्ति। यथा अत्ता, अत्तारु, अत्तारः मया एकः उपायः उक्तः, भवद्भिर्विज्ञातः। लुट्लकारे द्रष्टव्यम्। अत्ता अत्तारु सनः आर्धधातुकत्वेपि अद्धातुः अनिट् इति कृत्वा ततः परस्य वलादेः आर्धधातुकस्य इडागमः नास्ति, निषेधः अस्ति। एका च उपदेशे अनुदात्ता। सूत्रं स्मरन्ति, सूत्रार्थञ्च उपदेशे एकाच् अनुदात्तश्च
ततः परस्य वलादेः आर्धधातुकस्य इडागमो न भवति इति सूत्रस्य अर्थः। तस्मादयम् अनुदात्तः इन् धातुः पदधातुः एकाच् अतः ततः परस्य वलादेः आर्धधातुकस्य सनः इडागमः नास्ति अद् स इत्यस्ति। इदानीं सनः अर्धार्धसंज्ञायां सत्याम् इदानीम् एकं सूत्रं स्मर्तव्यमस्ति। लुङ्सनोः घसिल् इत्यस्ति। लुङ्सनोः घसिल् इति तत्र लुङि पूर्वमेव तद् वक्तव्यं। लुङ्सनोः घसिल् लुङि शनि च लुङ्लकारस्य प्रक्रियावसरे इदं सूत्रं व्याख्यातं वर्तते। अघसत् अघसताम् अघसन् इति रूपं तत्र प्रदर्शितं द्वितीयगणे अर्धातोः। तत्र सरिपरेपि घस्लादेशो भवति अर्धधातोः तसन्नस्ति तस्मात् घस्लादेशः घस्ल इत्यादेशः ऋकारस्य इत्संज्ञा। ऋकारस्य इत्संज्ञायाः फलं किम् इति चेत् तत्र लुङ्लकारे ज्ञातमस्ति खलु घसिल् इति लृदित्तयं भवति इत्यतः कुषादिद्युतादिलृदितः परस्मैपदेषु इत्येवं शिलेः अङ् प्रत्ययः विहितः अस्ति। तस्मात् अघसत् अघसताम् अघसन् इति रूपं तत्र साधितं तदेव फलम्। इदानीं विशिष्य लृदित्करणस्य अत्र सनि विशिष्टं फलं नास्ति। अस्तु इदानीं घस् स इत्यस्ति। अतः घस् इत्यस्यैव अनेकाल्त्वात् सर्वादेशः भवति अदित्यस्य स्थाने घस् सा। अत्र इदानीं आदधातोः स्थाने खलु अयं निष्पन्नः तस्मात् तस्यापि धातुत्वं वर्तते। परः सन्नस्ति सनः इडागमो नास्ति अस्यापि अनुदात्वात् एकाच्वाच्च एकाच उपदेशेन दात्वादित्येव निर्निषेधः अस्ति। तस्मात् घस् स इत्यस्ति। इदानीं किं कर्तव्यं सन्यगोः आदौ इडागमविचारः ततः द्वित्वम्। तत्र सन्यगोः सन्नन्तस्य व्यगन्तस्य च द्वित्वं स्यात् इति उच्यते। सन्नन्तं तस्य एकाचः द्वे प्रथमस्य इत्यादि ज्ञातव्यम्। अत्र एकाच प्रथमस्य एकाचः प्रथमः एकाच भवति घस् इति तस्यैव द्वित्वम्। अतः घस् घस् सा इत्यस्ति। इदं दृश्यते इति भाति मन्ये अहं घस् घस् स इत्यस्ति। पूर्वोऽभ्यासः अभ्याससंज्ञायां हलात् शेषः अभ्यासस्य आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते। तस्मात् घा घस् स इत्यस्ति। इदानीं कवर्गः वर्तते कुहोश्चुः इति सूत्रं स्मर्तव्यम्। अभ्यासकार्यार्थं यानि यानि सूत्राणि अपेक्षितानि तानि सर्वाणि स्मर्तव्यानि भवन्ति। इदन्तप्रक्रिया सर्वापि स्मर्तव्या भवति। अत्र कुहोश्चुः अभ्यासस्य कवर्ग अकारयोः चुः च भवति इति उक्तम्। अत्र कवर्गस्य चतुर्थः वर्णः वर्तते तस्मात् चवर्गस्य चतुर्थवर्णः एव अत्र भवति। घकारस्य झकारः भवति। झ घस् स इति झ इत्यस्ति। अभ्यासे कामि झ घस् स इति जातम्। झ घस् स। इदानीं सन्यतः सनिपरे अभ्यासस्य अतः इत्थं स्यात् जी घस् स इति जातम्। अत्र इदानीं सस्यार्धधातुके इति एकं सूत्रम्। सस्यार्धधातुके तथा वसुधातुः लृट्लकारे इदं सूत्रम् अस्माभिः ज्ञातमस्ति। वत्स्यति इति भवति।
वसनिवासे इति धातुः वत्स्यति इति वसस्याति इत्यवस्थायां तकारादेशः साधौ आर्धधातुके सनः अर्धार्थसंज्ञा वर्तते साधौ आर्धधातुके परे सकारादौ आर्धधातुकप्रत्यये परे पूर्वस्य सकारस्य तकारादेशः स्यात् इति उच्यते। किं जातम् इदानीं जी सकारः पुनः पूर्वत् लट् इप् शप् पररूप तपस्य किं जातं जिघत्सति इति रूपं सिद्धम्। जिघत्सति अत्तुमिच्छति जिघत्सति जिघत्सत जिघत्सन्ति साञ्चकार इत्यादि पूर्वोद्भवन्ति। तदुत्तरं किञ्चिदिव व्याख्यानं दृष्ट्वा गच्छामः। अथ अधभक्षण इति धातोः सनि गतिर् भावं स्मारयति लुङ्सनो गतिर् इति घस्थिते इतमाशङ्क्य आह एकाच इति नेडिति घसस् इति स्थिते आह सस्य तत्त्वमिति सस्यार्धात् इति भावः जिघत्सति जिघास जश्व श्चुत्वे च इति भावः। अस्तु एतावदेव। अनन्तरम् अत्यन्तं क्लिष्टः कश्चन धातुर्वर्तते ईर्ष्या। अस्माभिः प्रायेण ईर्ष्यति इत्येव प्रयुज्यते सन्नन्तस्य प्रयोगः बहुधा न क्रियते कुतो एव क्लेशः। सन्नन्ते संज्ञको हि द्वित्वे सति उच्चारणेव बहु क्लेशः जायते इति धातुः न प्रयुज्यते। अस्तु पश्यामः। इदानीं विग्रहः कथं वक्तव्यः? ईर्षितुमिच्छति इति अर्थविवक्षायां कर्मणसमानकर्तृकादिच्छायां वाचे सन् प्रत्ययः भवति स्थिते। इदानीम् अयं सेट् धातुः ईर्षिता ईर्षितारः सेट् धातुः इति कृत्वा धातोर्विहितत्वेन सनः आर्धसंज्ञा वर्तते अतः आर्धधातुः सेट् बलादेः इदागमः अस्ति ईर्ष्यो इष। अत्र क्लेशः कः अस्ति? संज्ञको इदानीं कर्तव्यमस्ति। तत्र अजादेर्द्वितीयस्य इति सन्नन्तस्य यङन्तस्य च प्रथमस्य एकाचः द्वे स्तः आदिभूतादचः परस्य तु द्वितीयस्य इति सूत्रार्थः। इत्युक्ते तत् सूत्रद्वयमपि योजयित्वा इति सूत्राणाम् अर्थः वर्णनीयः भवति। तत्र पठधातुः अस्माभिः ज्ञातमस्ति किमिति प्रथमस्य एकाचः द्वित्वं भवति इति ज्ञातम्। ईर्ष इति धातुः अजादिः वर्तते। आदिभूतादचः परस्य आदिभूतः अच् अत्र अजादेः अयम् आदिभूतः अच् अच्चासु अजादेः द्वितीयस्य आदिभूतादचः परस्य द्वितीयस्य इति अस्ति। अत्र कति एकाचो वर्तन्ते इति आदौ गणयामः। प्रथमः एकाच् अस्ति ईर्ष्। द्वितीयः एकाच् वर्तते श्यस्ति। श्यस् इति धातोः ततः इ स्वीकृतम् इति। तृतीयः एकाच् भवति त्रयः अत्र वर्तन्ते। तत्र द्वितीयस्य एकाचः इति। यद्यपि द्वितीयः एकाच् इति ईर्षि रेफोपि अन्त किन्तु रेफस्य द्वित्वा भागः नास्ति द्वित्वे भागो नास्ति रेफस्य। कुतः इति चेत् नन्दाः संयोगादयः नन्दाः संयोगादयः अचः परे
नदराः नद्विरुच्यन्ते इति खलु उक्तम्। तस्मात् तत्र रेफः न लिखितः मया। संयोगस्य आदिभूतः भवति रेफः ऋष् इत्यत्र अचः परश्च वर्तते। तस्मात् नन्द्रासंयोगादयः इति निषेधो भवति। अतः यदि द्वितीयस्य एकाचः द्वित्वं भवति तर्हि षिस् इति शब्दस्य भवति। परन्तु अत्र क्लेशः कः इत्युक्ते ईर्षते तृतीयस्य इति एकं वार्तिकम्। तत्र निच् प्रकरणे पूर्वस्मिन् प्रकरणे प्रायः अन्ते तद् उक्तं निच् प्रकरणे ईर्षते तृतीयस्य अर्थः ईर्षते तृतीयस्य एतत् वार्तिकमर्यादया एवमर्थो लभ्यते यद्यपि यतः प्रथमस्य एकाचः द्वित्वं भवति आदिभूतादिचः परस्य द्वितीयस्य एकाचः एकाच इत्येव स्वीकृतम् ईर्षते तृतीयस्य इति वार्तिककारेण पठितत्वा सामान्यतः एवमर्थो लभ्यते तृतीयस्य एकाचः इत्येव अर्थः लभ्यते। किन्तु अस्माकं नोर्माकारः कथयति तृतीयव्यञ्जनस्य इति। तृतीयस्य इत्युक्ते तृतीयं व्यञ्जनम् इत्यपि भवेत् अथवा तृतीयः एकाचिति वा भवितुमर्हति तृतीयस्य इत्येतावन्मात्रम् उक्तम्। तस्मात् तृतीयव्यञ्जनस्य इति एकः पक्षः तृतीयस्य एकाचः इति अपरः पक्षः। तत्र टिप्पणीकारैः लिख्यते यत्र तृतीयव्यञ्जनस्य व्यञ्जनस्य द्वित्वं कृत्वा यद्रूपं साधितं तत्र सङ्ख्यां विलिख्य स्थापयन्ति ते तृतीयव्यञ्जनस्य इति कथयितुः भारतनोर्माकारस्य मतेन इदम् अयं पाठः इति। तेन तत्र अरुचिः अस्ति ममापि तत्र अरुचिः अस्ति। कः इत्युक्ते यथा सूत्रकारेण प्रथमस्य एकाचः आदिभूतादिचः परस्य द्वितीयस्य एकाचः इत्येव स्वीक्रियते। ईर्षते तृतीयस्य इति अजादेर्द्वितीयस्य इत्यस्य अपवादतया इदं पठ्यते वचनम्। उत्सर्गमानदेशाः अपवादाः इति न्यायो अस्तु व्याख्यातुं शक्यते। ईर्षतेः द्वितीयस्य एकाचः द्वित्वे तृतीयव्यञ्जनम् वक्तुं शक्यते न भवति इति न। किन्तु स्वारस्यं कुत्र अस्ति यस्य एकाचः इत्यत्र स्वारस्यमस्ति इति भाति। बालनोर्माकारः क्वचित् एवं कथयति कथयतु नाम चिन्ता नास्ति उभयं वयं रूपं पश्यामः। इदानीं मुख्यपक्षं स्वीकृत्य रूपं साधयामः। सिद्धर्तव्यं सन्नन्तस्य सन्यगोः इति षष्ठ्यन्तनिर्देशो वर्तते। सन्नन्तस्य द्वित्वं भवति इत्येव उक्तं सनिपरे पूर्वस्य धातोः द्वित्वम् इति नास्ति। अतः सप्तमी न शनि यङि च परे इत्यर्थो न सन्नन्तस्य यगन्तस्य द्वित्वं भवति इत्येव उक्तं। तस्मात् सनः अपि द्वित्वविषयत्वं वर्तते। अतः तृतीयः एकाच् सम्भवति कृत्वा तृतीयस्य एकाचः स शब्दस्य द्वित्वं भवति। एवञ्च किं कर्तव्यमिदानीम् सा इत्यस्ति स इत्यस्यैव तृतीयस्य एकाचः द्वित्वं भवति। ईर्षि सा सा इत्यस्ति। इदानीम् अभ्याससंज्ञा वक्तव्या कस्य द्विरुक्तस्यैव अभ्याससंज्ञा वक्तव्या। अतः स शब्दस्य द्वित्वम् उक्तं तस्मात् स इत्यस्य अभ्याससंज्ञा। इदानीं पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः यद्यपि हल आदिः हल् शिष्यते अन्यः हल् नास्ति ह्रस्वः ह्रस्व एव अस्ति पुनः ह्रस्वः इति विधेयं भवति ह्रस्वः विधातव्यः पर्जन्यवल्लक्षणप्रवृत्तिः इति खलु वर्तते। यद्यपि सिद्धम् अस्ति चेदपि पुनः यत्र यत्र वर्तते तत्र सर्वत्रापि लक्षणं प्रवर्तनीयम् इति कृत्वा अत्र अभ्याससंज्ञायां सत्यां हलादिशेष ह्रस्वः इति सूत्रद्वयमपि प्रवर्तनीयम्। एवञ्च स इत्यस्ति। इदानीं सन्यतः
इत्येवम् इत्थं भवति सनिपरे अभ्यासस्य अतः इत्थं स्यात् अतः किं भवति ईर्षि सि इति अकारस्य इकारः सि इति जातम् इदानीं किं भवति अत्र इकारो वर्तते इति कृत्वा इणः परत्वात् अयं सन्प्रत्ययस्यैव अवयवः खलु सकारः आदेशप्रत्ययोः इत्येवं षत्वं भवति अत्रापि इणः परत्वमस्ति इत्यतः सकारस्य षत्वं भवति तदा किं जातम् ईर्ष्य ईर्ष्य शीशा इति जातम् रूपम् अनुमातुं क्लेशः वर्तते अत्र ईर्ष्यि शीशा इति जातम् प्रकृतिभागः इतः परं सनाद्यन्ता धातुः इति धातुसंज्ञा ततः लट् लकारः ईर्षि शीशति इति रूपं सिद्धम् ईर्षि शीशति इति अयं तृतीयस्य एकाचः द्वित्वं भवति इति पक्षे इदं रूपम् इदानीं तृतीयव्यञ्जनस्य इति बालनोर्माकारेण उक्तं खलु तन्मते किं रूपं भवति इति किञ्चित् द्रष्टव्यं पश्यामः अत्र ईर्षि इत्यत्र अजादे मया पूर्वं प्रदर्शितमासीत् प्रथमः एकाच् भवति ईर्ष्य इति द्वितीयः एकाच् भवति शिस् इति तृतीयः एकाच् भवति साचि इति द्वितीयस्य एकाचः द्वित्वे प्राप्ते अजादेर्द्वितीयस्य इत्येवं द्वितीयस्य एकाचः द्वित्वे प्राप्ते तदा उच्यते तृतीयव्यञ्जनस्य इति वक्तव्यं तदा तृतीयव्यञ्जनं किम् अत्र रेफः प्रथमव्यञ्जनं षकारः द्वितीयं अतः वक्तव्यं स्वररहित अचाररहितस्य केवलस्य इयो इत्यस्य द्वित्वं वक्तव्यं तन्मते तदा किं भवति ईर्ष ईर्ष इति जातम् यकारस्य द्वित्वं यु सा एवं भवति यकारस्य द्वित्वे इदानीं पूर्वोऽभ्यासः हलादिशयः ह्रस्वः इति वक्तुम् अच्छ नास्ति संज्ञतः इति वक्तुं तत्र अकारो नास्ति तत् किमपि भवति तदा ईर्ष्य क्षति रूपं किं भवति एवं भवति भवति अत्र विकारद्वयं यकारद्वयम् ईर्षि क्षति सन् तथैव अस्ति इणः परत्वात् सनः भवति यकारस्य द्वित्वं कृतम् ईर्षि क्षति इति रूपं भवति इदं रूपं प्रदर्शितं परन्तु औचित्यम् अहं न पश्यामि स्वारसिकं रूपं भवति ईर्षि शिशति इत्येव अस्तु बार्नोर्माकार प्रदर्शितम् अस्तु किञ्चित् पश्यामः तत्र बार्नोर्माकारेण रूपं प्रदर्शितं मूले तु तत्र मुद्रणः इति भाति मम तथा यु इति व्यञ्जनमात्रस्य द्वित्वम् उच्यते तदा रूपम् एतद् न भवति ईर्ष्ये ईषति इति न ईर्ष्ये क्षति इत्येव रूपं भवति प्रतीके सम्यक् उपात्तं तत्र लिख्यते बालनोर्मकारेण तथा च सन्नन्ते ईकारेफ षकार इकारशकार यकारद्वित्व इकारशकाः तत्तु अस्त्येव ईकार रेफ षकार यकारद्वित्व इकारशकाराः इदं रूपं साधु मूले तु किञ्चित् मुद्रणे दोषः अस्ति किञ्चित् बालनोर्मा ग्रन्थम् ईषत्
इसनोः द्वित्वमिति तृतीयस्य व्यञ्जनस्य विषये ईर्षि इस इत्यत्र यकारात् तस्य द्वित्वे तनः षत्वे रूपं तर्हि एतत् सम्यक् अस्ति। तदा ईर्षि ईकार रेफ शकार यकार द्वित्व शकाराः तृतीय ईकार रेफ शकार यकारेकार शकारेकार शकार अकाराः इति रूपं प्रदर्शितं। अत्र सर्वेषां लकाराणां रूपाणि मया न प्रदर्श्यन्ते। यतोहि ईर्षि शिषति इति लठि रूपोच्चारणे एव महान् क्लेशः जायते। शक्यते कष्टेन वक्तुं, परन्तु एवं पूर्वम् एकस्य धातोः इत्यत्र लकारं रूपं मुखस्य ईर्षि शिष्टि शिशिहाञ्चकार इति उच्चार्यते। अस्तु अग्रे गच्छ। अग्रे याति रुद ग्रहि स्वपि प्रच्छ संश्च। सन्नन्ते केचन सामान्यनियमाः स्मर्तव्याः भवन्ति। प्रथममुक्तम् अभ्यासकारी, द्वित्वम् अभ्यासकारी। ततः धातुसंज्ञायां सत्याम् आत्मनेपदं वा परस्मैपदं वा इति सः नियमः अस्ति। अनन्तरम् इति व्यवस्था। धातुः तर्हि तदा एव इडागमः भवति। धातुः अनिट् चेत् इडागमो न भवति। अयं सार्वत्रिको नियमो न सन्नन्ते। क्वचित् धातुः अनिट् चेदपि इडागमः विधीयते विशेषेण। सनः प्रकृतिभूतः धातुः सेट् चेदपि निषेधः क्रियते। तत् शनैः वयम् अग्रे पश्यामः। अपरः विशेषः कः इति चेत् सनः सन् इत्यस्ति नकारस्य संज्ञा वर्तते। अत्र कित्वं ङित्वं किमपि नास्ति, किन्तु सन कित्वम् आरोप्यते, अतिदेशः क्रियते। तदपि अस्माभिः ज्ञातव्यं भवति। सः विषयः यत्र अस्ति तदेव अत्र उपस्थाप्यते। तद्विदमुषप्रच्छश्च सूत्रमिदानीं रुद विद मुष स्वपि पृच्छः संश्च सन् च इत्यस्ति। द्वितीयाध्यायस्य द्वितीयपादे इदं सूत्रं। तत्र गाङ्कुटादिभ्यो ङित् इत्यारभ्य ङित्वाद्यतिदेशाः क्रियन्ते। ङित्वं कित्वं सार्वधातुकमपि असंयोगात् लिट् कित् इन्दि भवतिभ्यां च मृड मृद क्लिश वद वसह्वा इत्यस्ति। तत्र सम्पूर्णं सूत्रं न लिखामि, पुस्तके अस्ति। रुद विद सन् च इत्यस्ति। चकारादत्र मृड मृद गूध क्लिश वद वसः क्त्वा इत्यस्ति। क्त्वा प्रत्ययः स्वीकर्तव्यः। अनन्तरं कित् इति अनुवर्तते। असंयोगात् लिट् कित् इदं दृश्यते। रुद विद मुष ग्रहि स्वपि पृच्छः। इदानीं समाहारद्वन्द्वात् पञ्चमी। रुदश्च विदश्च मुषश्च अनन्तरं ग्रहिश्च। ग्रहीति इकारनिर्देशः। क्वचित् गृहीति पाठः, स एव पाठः युक्तः इति बालवर्माकारः कथयति। गृहीति यतोहि इकारनिर्देशः। ग्रह उपादाने इति धातुः। इक् स्थितौ धातुनिर्देशे इत्येवम् इक् प्रत्ययः भवति चेत् तदा तस्य कित्वात् ग्रहिज्या वै वष्टि विचति पृच्छति पृच्छति भृज्यतीनां इति च इति सूत्रेण सम्प्रसारणं भवति। सम्प्रसारणे पूर्वरूपे च सति
गृहि इति भवति इति तस्य आशयः। परन्तु सूत्रे लेखनावसरे ग्रहि इत्येव लिख्यते। भवतु, अयं विचारस्तु अस्ति। रुदा वीता मुष मुषश्च ग्रहिश्च स्वपिश्च पृच्छश्च प्रच्छश्च रुदविद मुषग्रहिष्वपि प्रच्छम् एतेषां समाहारः। तस्मात् पञ्चमी येभ्यः परः यः सन् प्रत्ययः सन् प्रत्ययः चकारात् क्त्वा प्रत्ययः उभयोः इदानीं किद्वद्भावः विधीयते। कित्वम् अतिदिश्यते। रुदादिभ्यः परः सन् कित् स्यात्। कित् स्यात् नाम ककारः इति यस्य सः अस्य कित्वं न वस्तु सहैव येभ्यः परः यः क्त्वा प्रत्ययः सोऽपि कित् भवति। प्रत्ययः कित् स्वाभाविकं त्वं वर्तते, अतिदेशस्य का आवश्यकता इति प्रश्नः। यद्यपि क्त्वाप्रत्ययस्य न, परन्तु अस्मिन् सूत्रे कित्वं विधीयते इत्यतैव उच्यते। क्त्वाप्रत्ययः इत्संज्ञा वर्तते, किन्तु यदा इडादिः क्त्वाप्रत्ययः भवति तदा न क्त्वासेत् इत्यस्ति। इडादिः क्त्वा किन्न स्यात् उच्यते। इडादिः इडागमः यदि भवति क्त्वाप्रत्ययस्य तस्य कित्वं नास्ति, कित् कार्यं न करोति इति तस्य अर्थः। एवं निषेधे प्राप्ते कित्वं भवति इति उच्यते। अत्र किमर्थम् एतत् सूत्रम् आरब्धमिति तत्त्वबोधनिकारः लिखति, तत् पठिष्यामः। इदानीं येभ्यः यदा सन्प्रत्ययः क्रियते तदा तस्य कित्वं भवति। आदौ वयं स्वीकुर्मः रुदधातु। रुदिरश्रुविमोचने इति वर्तते। रोदिति रुदितः रुदन्ति इति द्वितीयगणे अयं धातुः पठितः अस्माभिः। रोदितुम् इच्छति इत्यर्थे रोदनम् अत्र कर्म भवति। इच्छति क्रियायां समानकर्तृकत्वमपि अस्ति। तस्मात् धातोः सन् प्रत्ययः भवति रुद स। इदानीं रोदिति सेट् अयं धातुः, तस्मात् इडागमः जायते। इदानीं तस्य सनः कित्वं विधीयते। अयं सन् कित् भवति, कित्वं भवति। कित् फलं किमस्ति इति अत्र सन् आर्धधातुकं खलु। अत्र पुगन्तलघूपदस्य इति गुणस्य प्राप्तिः अस्ति, किन्तु अयं सन् प्रत्ययः कित् भवति इत्यतः इति च इति निषेधः भवति, गुणः न भवति। गुणनिषेधार्थम् अत्र कित्वं रुद इस इत्यस्ति। तत्र तत्त्वबोधिनीं पश्यन्तु एकवारं। रुदसाहचर्याद् वेत्तेरेव ग्रहणम् इति उक्तम्। रुद विद इत्यस्ति। अयं विदधातुः बहुधा लभ्यते। वेत्ति विन्ते विचारणे विदसत्तायां सत्तायां विद्यते ज्ञाने वेत्ति विन्ते विचारणे इत्यादि एकः श्लोकः वर्तते। बहुषु अर्थेषु बहुषु गणेषु अयं धातुः विदधातुः पठितः अस्ति। अत्र कस्य ग्रहणम् इत्युक्ते रुदसाहचर्यात्। रोदिति इति रुदधातुः द्वितीयगणे अस्ति। तत्साहचर्यात् विदधातुरपि द्वितीयगणीयः एव स्वीक्रियते। वेत्ति विदज्ञाने इति, वेत्ति वित्तः विदन्ति इति स एव गृह्यते। अस्तु, इदानीं रुद् स इत्यस्ति। तत्र रुद् इत्यत्र उक्तं पूर्वं सनः कित्वम् अतिदिश्यते इति। कथं चेत् कित्वकार्यार्थं गुणनिषेधरूपं कार्यम्। इदानीं रलो विपदाद्धलादेः संश्च इति एकं सूत्रम्। तेन विकल्पेन कित्वे प्राप्ते, अग्रे अस्ति तत् सूत्रं द्वितीयाध्यायस्य द्वितीयपादे। रलो विपदाद्धलादेः संश्च
सेटौ त्वासनौ कितौ स्तः इति उक्तम्। इकारोकारोपधातु हलादेः रलन्तात्, रल् इति प्रत्याहारः, हलादेः रलन्तात् परौ सेटौ त्वासनौ कितौ वास्तः इति उक्तम्। अत्र पश्यन्तु, उकारोपधः अयं धातुः वर्तते, उपधायाम् उकारः वर्तते रुदिति। हलादिः धातुः रलन्तः, रल् इत्युक्ते रल् प्रत्याहारे प्रायेण ह या वा यकारं वकारञ्च वर्जयित्वा अन्ये सर्वे व्यञ्जनवर्णाः रल् प्रत्याहारे अन्तर्भवन्ति। तस्मादयं रलन्तः धातुः, इकारोपधः। तस्मात् रुद् इस इत्यस्ति, तत्र पूर्वम् इडादिः सम्प्रत्ययः अस्ति, हलादिः रलन्तः उकारोपधः, तस्मात् परस्य इडादेः सम्प्रत्ययस्य कित्वं विकल्पेन विधीयते। एवं विकल्पे प्राप्ते, तत्र तो रुद इति धातुः साक्षात् नोपात्तः, सामान्यतः तत्र उक्तं रुदधातुरपि तादृशलक्षणलक्षितो लक्षितः इति कृत्वा तेन सूत्रेण विकल्पेन कित्वं तदा नित्यं कित्वम् इष्टम् इत्यतः अस्मिन् सूत्रे रुदधातुः ग्रहणमस्ति। एष कित्वं नित्यं भवति इति कृत्वा एकं रूपं साधयामः। अनन्तरं द्वितीयधातुं ग्रहीष्यामः। रुद् इस, इदानीं गुणस् न भवति इति खलु उक्तं, संज्ञकोः इति द्वित्वम्। अत्र प्रथमस्य एकाचः द्वित्वं, तस्य रुद् रुद् इस। इदानीं पूर्वोऽभ्यासः हलादिशेषः ह्रस्वः, एतेषु कार्येषु कृतेषु रू रु दि स इणः परत्वात् षत्वं। तदा किं जातं? दिश अग्रे ज्ञायते, रुरुदिशति इति, रुरुदिशति इति रूपं सिद्ध्यति। तत्र रुदसाहचर्या वेत्तेन विगणभ्यः रुदादि मुषाणां ग्रहणं, विदमुष एतेषां त्रयाणां ग्रहणं रलो विपदात् इति विकल्पे प्राप्ते। ग्रहेः नत्वा सेट् इति निषेधात् त्वायाः अप्राप्ते। तत्र ग्रहधातोः ग्रहणं कुतः इति चेत् ग्रहधातोः तत्र एडागमो न भवति, सनः हलन्ताच्च इति सूत्रेण लभ्यते कित्वं, किन्तु अत्र क्त्वा प्रत्ययस्य एडागमो न कित्वं न प्राप्तं ग्रहधातोर्विषये। न क्त्वासेट् इति निषेधो वर्तते। ग्रहधातोः क्त्वा प्रत्यये सति तद् एडागमः भवति, इडादिः क्त्वा प्रत्ययः कित् न भवति इति अस्ति, न क्त्वासेट् इति निषेधः। तन्निषेधं बाधित्वा पुनः कित्वं यथा स्यात् इत्येतदर्थम् अत्र ग्रहधातोः ग्रहणम्। अनन्तरं रुदविदमुषग्रहि स्वपि, स्वपि पृच्छि अनयोस्तु क्त्वा प्रत्ययस्य एवं प्रच्छधातुः उभावपि अनिटौ धातु। तत्र क्त्वा प्रत्यये सति इडादित्वं न क्त्वा प्रत्ययस्य, अक्त्वासेट् इति निषेधो न, अतः क्त्वा प्रत्ययः कित्तेव भवति, किन्तु सन् यदा अस्ति सनः कित्वं न प्राप्तम् इत्यतः अत्र कित्वं विधीयते। तदर्थम् अत्र स्वपि पृच्छोः ग्रहणम्। एकैकं रूपं सर्वेषाम्, अतः सूत्रे ये धातवः उपात्तः तेषां सर्वेषां रूपाणि पश्यामः। विदज्ञाने वेत्तुम् इच्छति, वेदितुम् इच्छति इत्यर्थे सन् प्रत्यये रुदधातुवत् प्रक्रिया विद सन्, तत्र इडागमः भवति, इडागमे सति विद इसा लोविपदाद्धलादेः संस्यादिसूत्रेण कल्पेन कित्वे प्राप्ते रुदविदमुषग्रहि स्वपि प्रच्छः संश्च इत्येवं नित्यं कित्वं विधीयते।
तस्मात् कित्वे गुणनिषेधः फलं द्वित्वे विध इषा षत्वे विविदिशा सनाद्यन्ता धातवः लटिति पिशपि पररूपे विविदिशति अग्रे अवधौ इदानीं संशयाः अथवा प्रश्नाः सन्ति चेत् अवसरः। अस्तु, एकं कार्यं कुर्वन्तु, प्रश्नाः सन्ति चेत् मह्यं प्रेषयन्तु, अहम् उत्तरं वक्ष्यामि। धन्यवादः। मङ्गलमः कुण्डेः महर्षिविरहर्देवं तोष्टूल्यमानोऽप्यगुणो विभुर्विजयते सर्वेभ्यः।